श्रीमहादेवस्तोत्रम्। देव्युवाच बालेति मत्वा भवभूतनाथ व्यामोहसेत् किं त्वमनिन्द्यवर्य स्वतन्त्रवृत्तिर्यदि वा तवेषा तदा दहिर्मामपि चाग्रसस्थाम्। यदि विश्वेश्वरो देवो ब्रह्मादीनां हरः शिवः प्रतारणे प्रवृत्तस्य चेत्को निवारयितुं समः। नाहं प्रतार्या भगवस्त्वामहं शरणं गता गतिर्नान्यास्ति मे देव तस्मान् मां त्रातुमर्हसि। त्वमेव चक्षुर्जगतस्त्वमेव वचसां पतिः त्वमेव धाता जगतो विधाता विश्वतो मुखः। नमाम्यहं देववरं पुराणा मुपेन्द्रवेद्योमरराजजुष्टं शशाङ्कसूर्याग्निमयं त्रिनेत्रं ध्यानाधिगम्यं जगतः प्रकाशं त्वां वाङ्मयाधारमनन्तवीर्यं ज्ञानार्णवं चैव गुणार्णवं च परात्परं धाम निधिं ससूक्ष्ममनादिमध्यान्तविहीनरूपं हिरण्यगर्भं जगतः प्रसूतिं नमामि देवं हरिणाङ्गचिह्नं पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषं तमालकण्ठं स्फटिकावदातं नमामि शम्भुं भुवनेकसिंहं दशार्धवक्त्रं सुरसिन्धुशीर्षं शशाङ्कचिह्नं नरसिंहदारुणं त्वां नमामि शरभरूपधरुरगीन्द्र राजहारं चलद्वलयभूषणं हरं वरद्विभूतमुकुटाचिताङ्घ्रिं नमामि हरिचर्मवसनं त्वां। यदक्षरं निर्गुणमप्रमेयं यज्ज्योतिरेकं प्रविदन्ति सन्तः दूरङ्गमं देवमनन्तमूर्तिं नमामि सूक्ष्मं परमं पवित्रं नमामि रुद्रं प्रमथाधिनाथं धर्मासनस्थं प्रकृतद्वयस्थं तेजोनिधिं बालशशाङ्कमौलिं कालेन्धनं वहनिरवीन्द्रुनेत्रं। देव्युवाच बालेति मत्वा भवभूतनाथ व्यामोहसेत् किं त्वमनिन्द्यवर्य स्वतन्त्रवृत्तिर्यदि वा तवेषा तदा दहिर्मामपि चाग्रसस्थाम्। यदि विश्वेश्वरो देवो ब्रह्मादीनां हरः शिवः प्रतारणे प्रवृत्तस्य चेत्को निवारयितुं समः। नाहं प्रतार्या भगवस्त्वामहं शरणं गता गतिर्नान्यास्ति मे देव तस्मान् मां त्रातुमर्हसि। त्वमेव चक्षुर्जगतस्त्वमेव वचसां पतिः त्वमेव धाता जगतो विधाता विश्वतो मुखः। नमाम्यहं देववरं पुराणा मुपेन्द्रवेद्योमरराजजुष्टं शशाङ्कसूर्याग्निमयं त्रिनेत्रं ध्यानाधिगम्यं जगतः प्रकाशं त्वां वाङ्मयाधारमनन्तवीर्यं ज्ञानार्णवं चैव गुणार्णवं च परात्परं धाम निधिं ससूक्ष्ममनादिमध्यान्तविहीनरूपं हिरण्यगर्भं जगतः प्रसूतिं नमामि देवं हरिणाङ्गचिह्नं पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषं तमालकण्ठं स्फटिकावदातं नमामि शम्भुं भुवनेकसिंहं दशार्धवक्त्रं सुरसिन्धुशीर्षं शशाङ्कचिह्नं नरसिंहदारुणं त्वां नमामि शरभरूपधरुरगीन्द्र राजहारं चलद्वलयभूषणं हरं वरद्विभूतमुकुटाचिताङ्घ्रिं नमामि हरिचर्मवसनं त्वां। यदक्षरं निर्गुणमप्रमेयं यज्ज्योतिरेकं प्रविदन्ति सन्तः। दूरङ्गमं देवमनन्तमूर्तिं नमामि सूक्ष्मं परमं पवित्रं नमामि रुद्रं प्रमथाधिनाथं धर्मासनस्थं प्रकृतद्वयस्थं तेजोनिधिं बालशशाङ्कमौलिं कालीन्धनं वहनिरवीन्द्रुनेत्रं। देव्युवाच बालेति मत्वा भवभूतनाथ व्यामोहसेत् किं त्वमनिन्द्यवर्य स्वतन्त्रवृत्तिर्यदि वा तवेषा तदा दहिर्मामपि चाग्रसस्थां। यदि विश्वेश्वरो देवो ब्रह्मादीनां हरः शिवः प्रतारणे प्रवृत्तस्य चेत्को निवारयितुं समः। नाहं प्रतार्या भगवस्त्वामहं शरणं गता गतिर्नान्यास्ति मे देव तस्मान् मां त्रातुमर्हसि। त्वमेव चक्षुर्जगतस्त्वमेव वचसां पतिः त्वमेव धाता जगतो विधाता विश्वतो मुखः। नमाम्यहं देववरं पुराणमुपेन्द्रवेद्योमरराजजुष्टं शशाङ्कसूर्याग्निमयं त्रिनेत्रं ध्यानाधिगम्यं जगतः प्रकाशं त्वां वाङ्मयाधारमनन्तवीर्यं ज्ञानार्णवं चैव गुणार्णवं च परात्परं धाम निधिं स सूक्ष्ममनादिमध्यान्तविहीनरूपं हिरण्यगर्भं जगतः प्रसूतिं नमामि देवं हरिणाङ्गचिह्नं पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषं तमालकण्ठं स्फटिकावदातं नमामि शम्भुं भुवनेकसिंहं दशार्धवक्त्रं सुरसिन्धुशीर्षं शशाङ्कचिह्नं नरसिंहदारुणं। त्वां नमामि शरभरूपधरुरगेन्द्र राजहारं चलद्वलयभूषणं हरं वरद्विभूतमुकुटाचिताङ्घ्रिं नमामि हरिचर्मवसनं त्वां। यदक्षरं निर्गुणमप्रमेयं यज्ज्योतिरेकं प्रविदन्ति सन्तः दूरङ्गमं देवमनन्तमूर्तिं नमामि सूक्ष्मं परमं पवित्रं नमामि रुद्रं प्रमथाधिनाथं धर्मासनस्थं प्रकृतद्वयस्थं तेजोनिधिं बालशशाङ्कमौलिं कालीन्धनं वहनिरवीन्द्रुनेत्रं। देव्युवाच बालेति मत्वा भवभूतनाथ व्यामोहसेत् किं त्वमनिन्द्यवर्य स्वतन्त्रवृत्तिर्यदि वा तवेषा तदा दहिर्मामपि चाग्रसस्थां। यदि विश्वेश्वरो देवो ब्रह्मादीनां हरः शिवः प्रतारणे प्रवृत्तस्य चेत्को निवारयितुं समः। नाहं प्रतार्या भगवस्त्वामहं शरणं गता गतिर्नान्यास्ति मे देव तस्मान् मां त्रातुमर्हसि। त्वमेव चक्षुर्जगतस्त्वमेव वचसां पतिः त्वमेव धाता जगतो विधाता विश्वतो मुखः। नमाम्यहं देववरं पुराणमुपेन्द्रवेद्योमरराजजुष्टं शशाङ्कसूर्याग्निमयं त्रिनेत्रं ध्यानाधिगम्यं जगतः प्रकाशं त्वां वाङ्मयाधारमनन्तवीर्यं ज्ञानार्णवं चैव गुणार्णवं च परात्परं धाम निधिं स सूक्ष्ममनादिमध्यान्तविहीनरूपं हिरण्यगर्भं जगतः प्रसूतिं नमामि देवं हरिणाङ्गचिह्नं पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषं तमालकण्ठं स्फटिकावदातं नमामि शम्भुं भुवनेकसिंहं दशार्धवक्त्रं सुरसिन्धुशीर्षं शशाङ्कचिह्नं नरसिंहदारुणं। त्वां नमामि शरभरूपधरुरगेन्द्र राजहारं चलद्वलयभूषणं हरं वरद्विभूतमुकुटाचिताङ्घ्रिं नमामि हरिचर्मवसनं त्वां। यदक्षरं निर्गुणमप्रमेयं यज्ज्योतिरेकं प्रविदन्ति सन्तः दूरङ्गमं देवमनन्तमूर्तिं नमामि सूक्ष्मं परमं पवित्रं नमामि रुद्रं प्रमथाधिनाथं धर्मासनस्थं प्रकृतद्वयस्थं तेजोनिधिं बालशशाङ्कमौलिं कालीन्धनं वहनिरवीन्द्रुनेत्रं। देव्युवाच बालेति मत्वा भवभूतनाथ व्यामोहसेत् किं त्वमनिन्द्यवर्य स्वतन्त्रवृत्तिर्यदि वा तवेषा तदा दहिर्मामपि चाग्रसस्थां। यदि विश्वेश्वरो देवो ब्रह्मादीनां हरः शिवः प्रतारणे प्रवृत्तस्य चेत्को निवारयितुं समः। नाहं प्रतार्या भगवस्त्वामहं शरणं गता गतिर्नान्यास्ति मे देव तस्मान् मां त्रातुमर्हसि। त्वमेव चक्षुर्जगतस्त्वमेव वचसां पतिः त्वमेव धाता जगतो विधाता विश्वतो मुखः। नमाम्यहं देववरं पुराणा मुपेन्द्रवेद्योमरराजजुष्टं शशाङ्कसूर्याग्निमयं त्रिनेत्रं ध्यानाधिगम्यं जगतः प्रकाशं त्वां वाङ्मयाधारमनन्तवीर्यं ज्ञानार्णवं चैव गुणार्णवं च परात्परं धाम निधिं ससूक्ष्ममनादिमध्यान्तविहीनरूपं हिरण्यगर्भं जगतः प्रसूतिं नमामि देवं हरिणाङ्गचिह्नं पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषं तमालकण्ठं स्फटिकावदातं नमामि शम्भुं भुवनेकसिंहं दशार्धवक्त्रं सुरसिन्धुशीर्षं शशाङ्कचिह्नं नरसिंहदारुणं त्वां नमामि शरभरूपधरुरगीन्द्र राजहारं चलद्वलयभूषणं हरं वरद्विभूतमुकुटाचिताङ्घ्रिं नमामि हरिचर्मवसनं त्वां। यदक्षरं निर्गुणमप्रमेयं यज्ज्योतिरेकं प्रविदन्ति सन्तः दूरङ्गमं देवमनन्तमूर्तिं नमामि सूक्ष्मं परमं पवित्रं नमामि रुद्रं प्रमथाधिनाथं धर्मासनस्थं प्रकृतद्वयस्थं तेजोनिधिं बालशशाङ्कमौलिं कालीन्धनं वहनिरवीन्द्रुनेत्रम्।